श्रीगणेशाय नमः अस्य श्रीचण्डीकवचस्य ब्रह्मा ऋषि अनुष्टुप्छन्दः चामुण्डा देवता अङ्गन्यासोक्तमातरुबीजम् दिग्बन्धदेवतास्तत्त्वम् श्रीजगदम्बा प्रीत्यर्थे जपि विनियोगः ॐ नमश्चण्डिकायै मार्कण्डेय उवाच ॐ यद्गुह्यं परमं लोके सर्वरक्षाकरं नृणाम् यन्नः कस्य चिताख्यातम् ब्रूहि पितामह ब्रह्मोवाच अस्ति गुह्यतमं विप्रसर्वभूतोपकारकं देव्यास्तु कवचम् पुण्यम् तच्छृण्णुष्व महामुने प्रथमं शैलपुत्रीति द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्टेति कूष्माण्डेति चतुर्थकम् पञ्चमं स्कन्दमातेति षष्ठं कात्यायनीति च सप्तमं कालरात्रिश्च महागौरीति चाष्टमं नवमं सिद्धिदात्री च नवदुर्गा प्रकीर्तिताः उक्तान्येतानि नामानि ब्रह्मणैव महात्मना अग्निना दह्यमानस्तु शत्रुमध्ये गतो रणे विषमे दुर्गे चैव भयार्ता शरणं गताः न तेषां जायते किञ्चिदशुभं रणसङ्कटे नापदं तस्य पश्यामि यैस्तु भक्त्या स्मृता नूनं तेषां सिद्धिः प्रजायते ये त्वां स्मरन्ति देवेशी रक्षसेतान्न संशयः प्रेतसंस्थातु चामुण्डा वाराही महिषासना ऐन्द्री गज समारूढा वैष्णवी गरुडासना माहेश्वरी वृषारूढा कौमारीशिखिवाहना लक्ष्मीपद्मासना देवी पद्महस्ता हरिप्रिया श्वेतरूपधरा देवी ईश्वरी वृषवाहना ब्राह्मी हंससमारूढा सर्वाभरणभूषिता इत्येतामादरः सर्वा इत्येता सर्वयोगसमन्विता नानाभरणशोभाढ्या नानारत्नोपशोभिता दृश्यन्ते रथमारूढा देव्यक्रोधसमाकुला शङ्खं चक्रं गदां शक्तिं हलं च मुसलायुधम् खेटकं तोमरं चैव परशुं पाशमेव च कुन्तायुधं त्रिशूलं च शार्गमायुधमुत्तमम् दैत्यानां देहनाशाय भक्तानामभयाय च धारयन्त्यायुधानीथं देवानां च हिताय वै नमस्तेऽस्तु महारौद्रे महाघोरपराक्रमे महाबले महोत्साहे महाभयविनाशिनी त्राहि माम् देवि दुष्प्रेक्षी शत्रूणां भयवर्धिनी ्यां रक्षतु मामैन्द्री आग्नेयामग्निदेवता दक्षिणेवतु वाराहि नैऋत्यां खड्गधारिणी प्रतीच्यां वारुणी रक्षेद् वायव्यां मृगवाहिनी उदीच्यां रक्षकौ देरी ईशान्यां शूलधारिणी ऊर्ध्वं ब्रह्माणि मे रक्षेदधस्तात् वैष्णवी तथा एवं दश दिशो रक्षे चा मुं दाशववाहना जयामि अग्रतस्थातु विजयास्थातु पृष्ठतः पाजिता वामपार्श्वे तु दक्षिणे चापराजिता शिखा मे द्योतिनी रक्षेतु मा व्यवस्थिता मालाधरी ललाटे ला च भ्रुवौ रक्षेद्यश्वसिनी